प्रयज्यवो मरुतो भ्राजदृष्टयो बृहद्वयो दधिरे रुक्मवक्षसाः ईयन्ते अश्वैः सुयमेभिराशुभिःशुभैयातामनुरथा अवृत्सदाः स्वयं दधिध्वेतविषी यथा विदबृहन्महान्त उर्पिया विराजथाः उतान्तरिक्षममिरे व्योजसाशुभं यातामनुरथा अवृत्सदाः साकं जाताः सुभवः साकमोक्षिताः श्रियेचिदाः प्रतरं वा वृधुर्नरा विरोगिणः सूर्यस्येव रश्मयः शुभं यातामनुरथा अवृत्सताः आभूषेण्यं वो मरुतो महित्वनन्दिदृक्षेण्यं सूर्यस्येव चक्षणम् उतोः अस्म अमृतत्वे दधातनशुभं यातामनुरथा अवृत्सताः उदीर यथा मरुतः समुद्रतो यूयं वृष्टिं वर्ष यथा पुरीषिणाः नवोदस्रा उपदस्यन्ति धेनवः शुभं यातामनुरथा अवृत्सताः यदश्वान्धूर्षु पृषतीरयुग्ध्वं हिरण्ययान् प्रत्यमुग्ध्वं विश्वा इल्पृधो मरुतो व्यस्यथ शुभं यातामनुरथा अवृत्सताः न पर्वता न नद्यो वरन्दवो यत्राचिध्वं मरुतो गच्छथे दुतल् कुतद्या वा पृथिवी याथना परिशुभं यातामनुरथा अवृत्सताः यत्पूर्व्यं मरुतो यच्च नूतनै यदुद्यते वसवो यच्च शस्यते विश्वस्य तस्य भवथा न वेदसः शुभं यातामनुरथा अवृत्सताः मृळतनो मरुतो मावधिष्टनास्मभ्यं शर्म बहुलं वियन्दनाः अधिस्तोत्रस्य सख्यस्य गातनशुभं यातामनुरथा अवृत्सताः यूयमस्मान्नयतवस्यो अच्छानिरंहतिभ्यो मरुतो गृणानाः जुषध्वन्नो हव्यदातीयजत्रा वयं स्यामपतयोरयीणाम्